वर्णवृद्धिं कुरु मे गृहे श्रीः कल्याणवृद्धिं कुरु मे गृहे श्रीः विभूतिवृद्धिं कुरु मे गृहे श्रीः सौभाग्यवृद्धिं कुरु मे गृहे श्रीः श्रीशाङ्घ्रिभक्तिं हरिद्यानदास्यं प्रसन्नमन्त्रार्धदृढैकनिष्ठां गुरुस्मृतिं निर्मलबोधबुद्धिं प्रदेहि मे देहि परं वदम् श्री पृथ्वीपतित्वं पुरुषोत्तमत्वं विभूतिवासं विविधार्धसिद्धिम् सम्पूर्णसिद्धिं बहुवर्षभोगां प्रदेहि मे भागविजन्म जन्मनि ययेकभुक्त्वो महमेकवर्षं विशुद्धतीः सप्ततिवारजापि विशुद्धतीः सप्ततिवारजापि त्रैलोक्यपूजिते देवी कमले विष्णुवल्लभे यथा त्वं सुस्थिरा कृष्णे तथा भवमयि स्थिरा ईश्वरी कमलाललाक्ष्मीश्चला भूतिर्हरिप्रिया पद्मा पद्मालया सम्पत्रमाश्रीं पद्मधारिणी वादसैतानि नामानि लक्ष्मी सम्पूजय पठेत् स्थिरलक्ष्म्यार्जनेतस्तः पुत्रदारादिभिः पुत्रदारादिभिः सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि उपनिद्रुदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारोऽयमीश्वर पदाम्बुरःस्येव येनाचयन्ति गिरिशौ समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढा स्ते जन्मजन्मसु भवन्ति वरादरिद्राः ये वै प्रदोषसमये परमे वरस्य कुर्वं चनन्यमनसोऽघ्रिसरोजपूजा नित्यं प्रवृद्धधनधान्यकलत्रपुत्रा सौभाग्यसम्पदधिका स्तैहैव लोके कैलासशैलभवने त्रिजगज्जनेत्रं गौरीं निवेश्य कनकाञ्चितरत्नपीठे नृत्यौ विधातुमभिवाचितशूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी द्रुतपल्लकी शतमखो वेणुं तधत्पद्मजा स्थालो निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपटुर्देवासमन्तात्स्थिता सेव्यन्ते तमनुप्रदोषसमये देवं मृणानि पतिं गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवरासुरसां गणाश्च येने त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एकेव पूज्योदनान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाधाः एषं ते तनयः पूर्वजन्मनि ब्रह्मणोत्तमः प्रतिग्रहेर्वयो नित्यं न दान्यदैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी न दोषपरिहाराद्धं चरणौ यातु शङ्करौ शरणं यातु शङ्करौ शरणं यातु शङ्करम् सुवर्णवृद्धिं कुरु मे गृहे श्रीः कल्याणवृद्धिं कुरु मे गृहे श्रीः विभूतिवृद्धिं कुरु मे गृहे श्रीः सौभाग्यवृद्धिं कुरु मे गृहे श्रीः श्रीशाङ्घ्रिभक्तिं हरिद्यानदास्यं प्रसन्नमन्त्रार्धदृढैकनिष्ठा गुरुस्मृतिं निर्मलबोधबुद्धिं प्रदेहि मे देहि परं वदं श्री पृथ्वीपतित्वं पुरुषोत्तमत्वं विभूतिवासं विविधार्धसिद्धिं सम्पूर्णसिद्धिं बहुवर्षभोगाम् प्रदेहि मे भाग्यविजन्म जन्मनि ययेकभुक्तो महमेकवर्षं विशुद्धतीः सप्ततिवारजापि विशुद्धतीः सप्ततिवारजापि त्रैलोक्यपूजिते देवी कमले विष्णुवल्लभे यथा त्वं सुस्थिरा कृष्णे तथा भवमयि स्थिरा ईश्वरी कमलाललाक्ष्मीश्चला भूतिर्हरिप्रिया पद्मा पद्मालया सम्पत्रमाश्रीं पद्मधारिणी वादसहितानि नामानि लक्ष्मी सम्पूजय पठेत् स्थिरलक्ष्म्यार्जनेतस्तः पुत्रदारादिभिः पुत्रदारादिभिः सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि उपनिद्रुदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारोऽयमीश्वर पदाम्बुरःस्येव येनाचयन्ति गिरिशौ समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढा स्ते जन्मजन्मसु भवन्ति वरादरिद्राः ये वै प्रदोषसमये परमे कुर्वं चनन्यमनसोऽघ्रिसरोजपूजा नित्यं प्रवृद्धधनधान्यकलत्रपुत्रा सौभाग्यसम्पदधिका स्तैहैव लोके कैलासशैलभवने त्रिजगज्जनेत्रं गौरीं निवेश्य कनकाञ्चितरत्नपीठे नृत्यौ विधातुमभिवाञ्चितशूलपाणौ देवाः प्रदोषसमयेनु भजन्ति सर्वे वाग्देवी द्रुतपल्लकी शतमखो वेणुं तधत्पद्मजा स्थालो निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपटुर्देवासमन्तात्स्थिता सेव्यन्ते तमनुप्रदोषसमये देवं गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवरासुरसां येणे त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एकेव पूज्योदनान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाधाः येषं ते तनयः पूर्व ब्रह्मणोत्तमः प्रतिग्रहेर्वयो नित्यं न दान्यदै सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी न दोषपरिहाराद्धं शरणौ यातु शङ्करं शरणं यातु शङ्करं शरणं यातु शङ्करम् सुवर्णवृद्धिं कुरु मे गृहे श्रीः कल्याणवृद्धिं कुरु मे गृहे श्रीः विभूतिवृद्धिं कुरु मे गृहे श्रीः सौभाग्यवृद्धिं कुरु मे गृहे श्रीः श्रीशाङ्घ्रिभक्तिं हरिज्ञानदास्यं प्रसन्नमन्त्रार्धदृढैकनिष्ठाम् गुरोस्मृतिं निर्मलबोधबुद्धिं प्रदेहि मे देहि परं वदं श्री पृथ्वीपतित्वं पुरुषोत्तमत्वं विभूतिवासं विविधार्धसिद्धिं सम्पूर्णसिद्धिं बहुवर्षभोगाम् प्रदेहि मे भाग्यविजन्म जन्मनि भुक्त्वो महमेकवर्षं विशुद्धीः सप्ततिवारजापि विशुद्धतीः सप्ततिवारजापि त्रैलोक्यपूजिते देवी कमले विष्णुवल्लभे यथा त्वं सुस्थिरा कृष्णे तथा भवमयि स्थिरा ईश्वरी कमलाललाक्ष्मीश्चला भूतिर्हरिप्रिया पद्मा पद्मालया सम्पत्रमाश्रीं पद्मधारिणी द्वादसहितानि नामानि लक्ष्मी सम्पूजय पठेत् स्थिरलक्ष्म्यार्जनेतस्तः पुत्रदारादिभिः पुत्रदारादिभिः सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीमि संसारमुल्बणमसारमवाप्य ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारोऽयमीश्वर पदाम्बुरहस्य एव ये नार्चयन्ति समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढा स्ते जन्म जन्म भवन्ति वरादरिद्राः ये वै प्रदोषसमये परमे वरस्य कुर्वं चनन्यमनसोऽघ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्रा सौभाग्यसम्पदधिका स्तैहैव लोके कैलासशैलभवने त्रिजगज्जनेत्रम् गौरीं निवेश्य कनकाञ्चितरत्नपीठे नृत्यौ विधातुमभिवाञ्छितशूलपाणौ देवाः प्रदोषसमये भजन्ति सर्वे वाग्देवी द्रुतपल्लकी शतमखो वेणुं तदत्पद्मजा स्थालो निद्रकरो रमा भगवती ज्ञेयप्रयोगान्विता विष्णुस्सान्द्रमृदङ्गवादनपटुर्देवासमन्तात्स्थिता सेव्यन्ते तमनुप्रदोषसमये देवं मृणानि पतिम् गन्धर्वयक्षपतगोरगसिद्धसाध्या विद्याधरामरवरासुरसां गणाश्च येने त्रिलोकनिलया भूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एकेव पूर्योदनान्ये हरिपद्मजाः तस्मिन् महेशे विधिने जामाने सर्वे प्रसीदन्ति सुराधिनादाः एषं ते तनयः जन्मनि ब्रह्मणोत्तमः प्रतिग्रहेर्वयो नित्यम् न दान्यदैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी न दोषपरिहारार्थं शरणं यातु शङ्करौ शरणौ यातु शङ्करौ शरणं यातु शङ्करम् इति श्रीलक्ष्मीस्तोत्रप्रदोषाष्टकं सम्पूर्णम्